नारायणाखिल गुरो भगवन्नमस्ते नारायणीयम् दशकम् नापत्योम्बत् वृन्दावनप्रवेश भवत्प्रभावा विदुरागि गोपाः तरुप्रभादादिकमत्र गोष्ठे अहेतुमुत्पादगणम् विशङ्क्य प्रयादुमन्यत्र मनो विदगो भवर्यः जगौ भवत्प्रेरण नूनम् इद प्रतीक्ष्याम् विभिन्नम् मनोज्ञम् वृन्दावनम् मामविराजतीति बृहद्वनम् तद्गनुनन्दमुख्याः विदाय गौष्ठी गरिष्टयानानुभता विचेलुः अनो मनोत्यध्वनिदेऽनुपाली गुरप्रणान्दादरदोऽवधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायदमार्गदैर्घ्यम् प्रसूनकुन्द प्रमुख द्रुमौघम् अमोधदाः शाद्वल सान्द्रलक्ष्म्या हरिन्मणि कुट्टिमपुष्टशोभम् निर्व्यूड निवास वेदेषु अशेष गोबेषु सुहासितेषु वन विमिश्रित पर्यगलोगदास्त्वम् पराळमार्गा गद निर्मलाबाम् मराळकूजा कृतनर्मलाबाम् निरन्तरस्मेर सरोजवक्त्राम् कळिन्द कन्याम् समलोगयस्त्वम् मयूरकेगा शदलोभनीयम् मयूघमाला शबलम् मणीनाम् रिञ्जलोकस्पृशमुच्चशृङ्गैः गिरिम् च गोवर्धनमैषदास्त्वम् समम् तदो को समम् ददो यत्र तदस्त कुडिलामपश्यक कलिन्दजाम्राघवतीमिवैकाम् तदा विधेऽस्मिन् विपिने पशव्ये समुत्सुको वल्सगण प्रचारे चरन् कुमारकैस्त्वम् समीर रेखादिब पाहिरोखाद् सर्वत्र गोविन्द नाम सङ्कीर्तनम् गोविन्द गोविन्द नारायणा अखिल गुरु भगवन्नमस्ते हरे कृष्णा गुरुवायरप्पा नारायण नारायण नारायण